मां दुर्गा जी का सबसे शक्तिशाली मंत्र सुनते ही आपका दुश्मन पागल होकर मल्हार गाने लगेगा। मल्हार एक ऐसी राग है जिसे संगीत सम्राट मियां तानसेन द्वारा बनाई गई है। यह एक अद्भुत रचना थी और इसे 16वीं शताब्दी में बनाया गया था। मियां की मल्हार एक मानसून राग है जिसका उपयोग धरती को भिगोने और मानसून का स्वागत करने के लिए, बारिश को अभिमंत्रित और सम्मिलित करने के लिए लोकप्रिय है। मल्हार का राग बहुत ही कठिन होता है भक्तों। कहा जाता है कि मल्हार का राग कुछ लोग उस परिस्थितियों में भी गाने लगते हैं जब उन्हें पागलपन का दौरा लगता है। उस पागलपन की वजह से पागल व्यक्ति कुछ भी गाते हुए अशुद्ध गीतों के उच्चारण को मल्हार राग का रूप देते हुए संबोधित करते हैं। आज मैं जिस मंत्र का उच्चारण पाठ करने जा रहा हूं, यह मां दुर्गा का बहुत ही शक्तिशाली और अति प्रभावशाली मंत्र है भक्तों। अगर आप किसी शत्रु बाधा से ग्रसित हैं या अपने जीवन में सभी प्रकार के शत्रुओं से मुक्त रहना चाहते हैं तो इस मंत्र को सुनते समय अपने जीवन से सभी दुष्ट शत्रुओं को दूर रखने और सभी मनोकामनाओं की पूर्ति करने की विनती मां दुर्गा से करते हुए मंत्र संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा अंत तक यानी पूरा 108 बार जरूर सुने। आपका शत्रु अभी से परास्त होने लगेगा क्योंकि माता दुर्गा का यह बहुत ही शक्तिशाली और प्रभावशाली मंत्र है भक्तों। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानि परो मोक्षः अस्तूयते सान किंजन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानि परो मोक्षः अस्तूयते सान किंजन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानि परो मोक्षः अस्तूयते सान किंजन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानि परो मोक्षः अस्तूयते सान किंजन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानि परो मोक्षः अस्तूयते सान किंजन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानि परो मोक्षः अस्तूयते सान किंजन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोस्तुते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सानकिञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। ऐश्वर्य यत् प्रसादेन सौभाग्य आरोग्य सम्पदः। शत्रुहानि परो मोक्षः अस्तूयते सान किञ्जन। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते। भयेभ्यास्त्रहीनो देवी दुर्गे देवी नमोऽस्तु ते। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करें। मां दुर्गा आपके सभी कष्टों का निवारण और सभी मनोकामनाओं की पूर्ति अवश्य करेंगी भक्तों।